यः सर्वत्रानभिस्नेहः ततः प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता. He who is everywhere without attachment, on meeting with anything good or bad, who neither rejoices nor hates, his wisdom is fixed. Yah, he, sarvatra, everywhere, anabhisnehaha, without attachment, tatta, that, prapya, having obtained, shubha shubham, good or evil, na, not, abhinandati, rejoices, na, not, dveshti, hates, tasya, of him, prajna, wisdom, pratishthita, is fixed. यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता. यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता. अभिनन्दन रिजॉइस, अनभिस्नेहः विथाउट अटैचमेंट, यत्र सर्वान् अनभिस्नेहः, अनभिस्नेहः विथाउट अटैचमेंट, शुभाशुभम गुड और ईविल, अभिनन्दति रिजॉइस, द्वेष्टि हेट्स, प्रतिष्ठिता फिक्स्ड. यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता. He who is everywhere without attachment, on meeting with anything good or bad, who neither rejoices nor hates, his wisdom is fixed.